निप्रयोजन निप्रयोजनस्य तस्य प्रतिपादने सुकारस्य अनवधेयवचनप्रसंगादिति भावः। अध्ययनं तर्हि पूर्ववृत्तम् अस्तु इति आशंकते अथ इति। अध्याप अध्यापनविधि अध्ययनस्य अनुष्ठापकः न स्वविधिः निर्नियोज्यत्वादिति प्राभाकरा वदन्ति। तथा अभ्युपगमे अध्यापनविधिना लब्धानुष्ठानस्य अध्ययनस्य अधिकार्यपेक्षाभावात् अर्थज्ञानकामोऽधिकारी न कल्पनीय इति अर्थज्ञानस्य अध्ययनविध्यङ्गीकृत फलत्वाभावेन विचारस्य अध्ययनं प्रति फलोपकार्याकाङ्क्षत्वाभावात् विचारे वेदाध्ययनस्य नियतसामग्रित्वेन पूर्ववृत्तत्वं न सिद्ध्येद् इति मत्वा अध्ययनं स्वविधिप्रयुक्तमिति दर्शयितुं विशिनष्टि अष्टवर्षौ इत्यादिना विशेषणचतुष्टयेन एवं अध्यापनविधिप्रयुक्ताध्ययनस्य कल्पयन्ति। अध्ययनविधिः न स्वविषयानुष्ठापकः निर्नियोज्यत्वात् न च अध्ययनविधिः न स्वविषयस्य अनुष्ठापकः निर्नियोज्य। तस्य हेतुः किम्? अध्ययनविधेः अनुष्ठापकत्वाभावे हेतुः किं प्रदत्तं? हेतुः किमासीत्? निर्नियोज्यत्वात्। अच्छा, तत्र निर्नियोज्यत्वात् श्रुतिवाक्येन तत्र न नियुज्यते। जी। अस्मिन् कथमन्यपुरुषगम्याचार्य को आसीत् अयमाशयः नियमोपासिता। पृष्ठसङ्ख्या को दत्ता? त्रयोविंशतितमे पृष्ठे अस्ति। त्रयोविंशः। अधस्तने पंक्तिषु प्रचलति स्म। शास्त्रारम्भे शिष्टाच्च जातं परन्तनीयपङ्क्ति बहुजनादिषु एवं नियमः नास्ति। अच्छा, अत्र अध्ययनं हि पूर्ववृत्तत्वम् अस्तु इत्याशङ्कते अथ इति अध्यापनविधिः अध्ययनस्य अनुष्ठापकः न स्वविधिः। स्वयं तत्र स्वाध्यायोऽध्येतव्यः इत्यादिवत् अध्यापनविधिः अध्ययनस्य अनुष्ठापकः वर्तते। स्वातन्त्र्येण अध्यापनविधिः न भवति। असति अध्येतृषु असत्स्वध्यापनान् अनुपपत्ते निर्नियोज्यत्वादिति प्राभाकराणां मते तत्र हेतुः निर्नियोज्यत्वं भवति। स्वाध्यायोऽध्येतव्यः इत्यत्र तु श्रुतिः नियोगः वर्तते, किन्तु अध्यापनविधि अध्यापयीत अत्र नियोज्यत्वं नास्ति, नियोज्यत्वाभावः। तथा अभ्युपगमे अध्यापनविधिना लब्धानुष्ठानस्य अध्ययनस्य अधिकारी अपेक्षा अभावात् निर्नियोज्यत्वात् अर्थज्ञानकामो अधिकारी न कल्पनीयः इति अर्थज्ञानस्य अध्ययनविध्यङ्गीकृतफलत्वाभावेन विचारस्य अध्ययनं प्रति फलोपकारी अंगत्वाभावात्। तो अध्ययनम् इति अनेन केवलम् अक्षरग्रहणम् एव स्वीक्रियते। उच्चारण प्रत्युच्चारण तारतम्येन अक्षरग्रहणम् एव अध्यापनम् इति भवति। विचारे वेदाध्ययनस्य सामग्रीत्वेन पूर्ववृत्तत्वं न सिद्ध्येत इति मत्वा अध्ययनं स्वविधिप्रयुक्तम् इति दर्शयितुं विशिनष्टे। पठ्यताम्। अष्टवर्षत्वादिना विशेषणचतुष्टयेन एवम् प्रयुक्तत्वम् अध्ययनस्य कल्पयन्ति। अध्ययनविधिर्न स्वविषयानुष्ठापकः निर्नियोज्यत्वात्।
न च विश्वजिन्यायेन नियोज्यः कल्पनीयः विश्वजिता यजेत अत्र न्यायः अत्र निर्नियोज्यत्वं विश्वजित न्यायेन न कल्पनीयः स्वर्गकामादि नियोज्यैः दर्शपूर्णमासादिभिः प्रयाजादीनामिव आचार्यक कामनियोज्येन अध्यापन विधिना अध्ययनस्य प्रयुक्तिः संभवेत् जी कल्पनापेक्षणत्वात् कल्पना अनपेक्षणत्वात् अनपेक्षण अच्छा हाँ कल्पना अनपेक्षणात् जी स्वामी तथा ही उपनयन पूर्वक अध्यापनात् आचार्यकम निष्पद्यते जी उपनीयतु यः शिष्यम् इत्यादि स्मरणात् तदनुसारेण अष्टवर्षादि उपनीयतु यः शिष्यम् इत्यादि स्मरणात् तदनुसारेण अष्टवर्षादिषु तौ आत्मनेपदबलाद् उपनयने अत्र अष्टवर्षं माणवकम् उपनयीत अस्मिन् किं मुख्यत्वं भवति कस्य ब्राह्मणस्य न न न न मुख्यत्वं ब्राह्मणस्य न भवति आत्मनेपदबलात् अष्टवर्षं ब्राह्मणम् उपनयीत जी तं कृष्णवेदम् अध्यापयेत् तो जी अत्र बलीयस्त्वं भवति कस्य आत्मनेपदस्य जी आचार्य कर्तव्यमेतत् जी एवम् अध्यापन विधि प्रयुक्तत्वम् अध्ययनस्य कल्पयन्ति अध्ययन विधिः न स्वविषयानुष्ठापकः निर्नियोज्यत्वात् अध्ययन विधिः स्वविषयानुष्ठापकः निर्नियोज्यत्वात् न च विश्वजित् न्यायेन नियोज्यः कल्पनीयः स्वर्गादिकामादि नियोज्यैः दर्शपूर्णमासादिभिः प्रयाजादीनामिव आचार्य काम नियोज्य आचार्यक काम नियोज्येन अध्यापन विधिना अध्ययनस्य प्रयुक्तिः संभवेत् कल्पना अनपेक्षणात् तथा ही उपनयन पूर्वक अध्ययनात् अध्यापन आचार्यकं निष्पद्यते तो अत्र आचार्यत्वं कथम् अध्येदं गर्भात् अष्टमे मासे गर्भात् अष्टमे वर्षे ब्राह्मण उपनयित तत्र ब्राह्मणत्वम् और क्षत्रियादीनां 12 अष्टादश इत्यादि तारतम्येन ब्राह्मणादीनाम् उपनयनं तु तत्र अधिकारः स्पष्टम् आचार्यकम् अध्यापनादाचार्यकं कथं निष्पद्यते उपनीयतु यः शिष्यम् इत्यादि स्मरणात् स्मृतिः वर्तते वेदान् अध्यापयेत् यः तदनुसारेण अष्टवर्षादिषु तौ आत्मनेपदबलाद् उपनयने प्रतीयमानस्य आचार्यकस्य आचार्यकहेतुत्वस्य तन्निर्वर्त्य अध्यापनद्वारा द्वारकत्वकल्पना औचित्यात् तदाचार्यकं यद्यपि आधाननिष्पाद्यम् आवाहनीयत्वादि आहवनीयत्वादिकम् इव अलौकिकातिशयं रूपं न स्वतः पुरुषार्थः आचार्यकं यद्यपि आधाननिष्पाद्यम् आहवनीयत्वादिकम् इव तत्र आधानादिवत् निष्पाद्यादिकम् आहवनीयात्यादिकम् इव अलौकिकातिशयरूपं न स्वतः पुरुषार्थः तथापि आचार्याय दक्षिणां देया इत्यादि स्मरणात् दक्षिणादानादि हेतुत्वेन गौणपुरुषार्थो भवति इत्यतः तत्कामो अध्यापनविधौ नियोज्य इति संयोज्यकेन तेन विधिना अध्यापनं तावत् प्रयुज्यते स्पष्टम् जी स्वामी अच्छा यद्यत् तद् यद्यपि लौकिकेन अपि अध्ययनेन निर्वहति
तो अत्र अलौकिकत्वं ये लौकिकेन नाम स्मृति इतिहास पुराणादि प्रसंगेपि न्याय व्याकरणादि अध्यापन विधेपि एवमेव तत् लौकिकेनापि अध्ययनेन तन्निर्वाहः भवति एव। तथापि उपनयनद्वारा विहितस्य एव अध्ययनस्य तेन प्रयुक्तिः। तो यद्यपि ये दक्षिणादानादि हेतुत्वेन गौणपुरुषार्थः प्रयुक्तिः कथम् उपनयनं तावद् अध्यापनाङ्गम्। उपनयनम् अध्यापनाङ्गम् उपनीयतु ये अध्यापनाङ्गम् उपनयनम्। तत्र उपनयने पुनः ये परस्मैपदे अन्यस्य माणवकस्य तम् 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 तमुपनयीत तमध्यापयीत इति अध्यापनाङ्गम् उपनयनम्। उपनीयतु यः शिष्यम् इति स्मृतौ उपनयनाध्यापनयोः समानकर्तृकत्वप्रतिपादनात्। किं तावत् प्राप्तं? येन उपनीयते तेनैव अध्याप्यते। अग्रे वक्ष्यति यदि गुरुः यावत् समावर्तनं यदि गुरुः म्रियेत् चेत् प्रव्रजेत चेत् सन्यासी वा भूयात्। तो तदनन्तरं तेन माणवकेन द्वितीयेन गुरुणा उपनयनप्रभृति पुनः तस्य अध्यापनं भवति इति अग्रे अस्य प्रसङ्गः आगमिष्यति। उपनयनं तावध्यापनाङ्गम् उपनीयतु यः शिष्यम् इति स्मृत्वा उपनयनाध्यापनयोः समानकर्तृकत्वप्रतिपादनात्। अष्टवर्षं ब्राह्मणोपनयीत तमध्यापयीत इति श्रुतौ तत्शब्दपरामृष्टोपनीतस्य अध्यापन अनन्यावगमात्। स्पष्टम्? जी शांति। उपनीय इति आत्मनेपदश्रुत्या अध्यापनफलस्य आचार्यकस्य उपनयनफलत्वप्रतिपादनच्च। अत्र पुरा नीय प्रापणे इति इत्यस्य पितॄणा आचार्य समीपे नयनम् इति पक्षः अपि तत्र विचारितः, उपरि विचारितः। किन्तु अत्र वाक्ये नियोज्य अत्र वाक्ये किं वर्तते? नियोज्य वाक्ये वर्तते उपनयीत। तो उपनयीत ये पितॄणा तत्र आचार्य समीपे नयनम् अत्र तत्र न सिद्ध्यति, अत्र उपपन्नं नास्ति। तमध्यापयीत इति श्रुतौ तत्शब्दपरामृष्टोपनीतस्य स्वाध्यापनात् अनन्यावगमात्। उपनीय इति आत्मनेपदश्रुत्या ये उपनीय भुक्त्वा व्रजति इत्यादिवत् इति आत्मनेपदश्रुत्या अध्यापनफलस्य आचार्यकस्य उपनयनफलत्वप्रतिपादनात् च। उपनयनस्य च उपनेयासक्तिः प्रयोजनं दृश्यत इति तद्वारेणैव तदङ्गम्। उपनेय माणवकस्य आसक्तिः उपनयने या दृश्यते तद्वारेणैव तदङ्गम्। दृष्टद्वारे संभवति अदृष्टद्वारकल्पना अयोगात्। न चाध्यापनं प्रति अनुपयोगिनम् उपनेयस्य उपनेयस्य आसक्तिः अध्यापनोपकारिणी इति उपनेयस्य अध्यापन अपेक्षित व्यापार आकांक्षायाम् उपनयनं प्रक्रम्य विधीयमानमध्ययनं तद्व्यापारतया कल्प्यत इति तत्र उपनयनद्वारा विहितस्य अध्ययनस्य अध्यापन विधिना प्रयुक्तिरितिः। अध्यापनं प्रति उपयोगिनम् उपनेयस्य आसक्तिः अध्यापनोपकारिणी इति उपनेयस्य अध्यापनापेक्षित व्यापाराकांक्षायाम् उपनयनं प्रक्रम्य तत्र माणवका विभवन्ति शोभनं तत्र उपनीय अस्माकम् उपनयनं भवेत्, तदनन्तरं वयं वेदम् अध्येष्यामः। तो उपनेयस्यापि आसक्तिः तत्र भवति न वा? क्यों जी मणि जी? जी शांतिरण। एतद् विघटनाय उपनयनम् अध्ययनस्याङ्गं नाध्यापनस्य इति दर्शयितुम् आद्यविशेषणम् उपनयनम् अध्ययनस्यङ्गम् तमध्यापयीत। उपनयीत
तमध्यापयीत अतैव उपनयनस्य अध्ययनांगत्वम् अध्यापनस्य न तु अध्यापनस्य जी इति दर्शयितुं वाद्यविशेषणम् उपनयनम् उपनेय ब्राह्मणात्यर्थम्। अत्र उपनेयः उपनेयत्वे सति ब्राह्मणे वसन्ते ब्राह्मणोपनयीतो ग्रीष्मे राजन्यं शरदि वैश्यम् इति द्वितीया श्रुतिभिः तथावगमात् तादर्थ्यं च वसन्ते ब्राह्मणमुपनीयत तादर्थ्यं च तदीयकार्याध्ययनाङ्गत्वेन तदुपयुक्तम् उपयुक्ते निर्वहति न तु अन्यदीय कार्याध्यान अध्यापनाङ्गत्वेन अन्य उपयुक्तत्व इति। तत्र युक्तिं सूचयितुं ब्राह्मणादि उपयुक्त इति उपनयन विशेषणम्। यद्यपि यागेन स्वर्गं भावयेदित्यादि द्वितीया श्रुत्यावगतं निर्वर्त्य निर्वर्त्यकर्मकत्वं कार्याङ्गत्वं विनापि सम्भवति तथापि संस्काररूपक्रियायाः कर्मार्थत्वं कार्यान्तराङ्गत्वेनैव निर्वाह्यम्। संस्काररूपक्रियायाः कर्मार्थत्वं कार्यान्तराङ्गत्वेनैव अत्र निर्वाहः भवति। यद्यपि यागेन स्वर्गं भावयेत् इत्यादि द्वितीया श्रुति अवगतं निर्वर्त्यकर्मं कार्यान्तरङ्गत्वं विना विसम्भवति तथापि संस्काररूपक्रियायाः कर्मार्थत्वं कार्यान्तराङ्गत्वेनैव निर्वाह्यं। भूत एतावता अस्माभिः विचारितम् आसीत्। भूत भावी उपयोगं हि द्रव्यं संस्कारमर्हति। संस्कृतेन प्रोक्षणादिभिः संस्कृतं द्रव्यं भूत भावी उपयोगं तस्य संस्कारः संस्कारप्रयोजनं तस्य उपयोगमेव संस्कारप्रयोजनं मुख्यम् इति न्यायात्। ततश्च उपनयनसंस्कृतस्य भूतोपयोगाभावात् उपनयनसंस्कारे तस्य भूत उपयोगं तु न सिद्ध्यति। भावी उपयोगे उपनीय ब्रह्मव्रतधरः अस्य ये उपनीतस्य माणवकस्य ब्रह्मव्रतधरः इत्यपि पर्यायः भवति। तस्याध्यापनाङ्गत्वादिना अध्ययनं कुर्वन् माणवकद्वारा तस्य अङ्गं भवति इति वक्तव्यत्वात् उपनयने पूर्ववृत्ते सति प्रथम उपनिपतितम् उपनेय गतत्वेन अन्तरङ्गं चाध्ययनं प्रत्येव अङ्गत्वं प्रयुक्तं न तु अध्यापनं प्रति इति शङ्कान्तरनिराकरणं तत्पूर्वकं युक्तन्तरं च सूचितं सूचयितुम् उपनयनाङ्ग अङ्गकस्य इति अनुक्त्वा उपनयनसंस्कारपूर्वकस्य इति उक्तं। तत्र उपनयनाङ्गत्वं पदं तत्र नास्ति। अध्यापनस्य उपनयनसंस्कारपूर्वकस्य भवति। उपनयने पूर्ववृत्ते सति उपनयनसंस्कारे तत्र पूर्ववृत्तत्वं भवति। प्रथम उपनिपतितम् उपनेयगत गतत्वेनन्तरङ्गं चाध्ययनं प्रति एव अङ्गत्वं युक्तं न तु अध्यापनं प्रति इति। तत्र अध्ययनं प्रति एव अङ्गत्वं न तु अध्यापनं प्रति इति शङ्कान्तरनिराकरणं तत्पूर्वं युक्त्यन्तरं च सूचयितुम् उपनयनाङ्गकस्य इति अनुक्त्वा उपनयनसंस्कारपूर्वकस्य इत्युक्तं। तत्र उपनयन इत्यस्मिन् यत् अस्मिन् शास्त्रे यत् लिखितं यत् प्रथमवाक्यं किमासीत्? 8 वर्षं माणवकम् उपनयीत द्वितीयं तमध्यापयीत। तो अत्र एतेषाम् अध्यापनाङ्गत्वेनैव उपनयनस्य संस्कारः अत्र प्रतिपादितम्। उपनयन अङ्गकस्य इति अनुक्त्वा उपनयनसंस्कारपूर्वकस्य इति युक्तम्। अनेन उपनयनाध्ययनयोः आम्ना इत्यनयोः आम्नान पौर्वापर्यम् अप्यत्र विवक्षितम्।
स्वाध्यायोऽध्येतव्य इति उत्तरवाक्यान्वयो अन्वयिनो अध्ययनविधिग्रहणस्य काकाक्षिन्यायेन पूर्ववाक्येऽपि अन्वयात्। यदि यह विचारितम् अस्माभिः। क्यों जी शिवमुनि जी? जी स्वामिचरण। यह काकाक्षिन्यायेन पूर्व उभयोः अनेन ग्रहणं भवति। उभयोः वाक्ययोः अनेन उपनयनाध्ययनयोर् एकवाक्यता भवति। यतो हि उपनयनस्य अध्ययन अंगत्वं भवति इति वाक्यप्रमाणेनापि तस्य अध्ययनांगत्वम् इति तेन सूच्यते, तस्य उपनयनस्य। इदानीं शंका भवति, ननु च उपनीते इति आत्मनेपदश्रुति वाक्यप्रामाणबलवद्वति इति चेत् न। उपनयीत इत्यस्मिन् आत्मनेपदश्रुतिः वाक्यप्रमाणात् व्याकरणप्रमाणात् बलवती भवति। उपनयीत, यत्र उपनयीत इति तस्याः वाक्येन विरोधः भावात्, तदा हि आचार्यकहेतुत्वविशिष्टं समीपप्रापणरूपेण धात्वर्थेन प्रत्याह्यते, न तु आहत्य अग्रे किं वर्तते, धात्वर्थस्य अध्यापनांगत्वं बोध्यते। तो अत्र नियः इति प्रत्यय नयते इति धातोः नयतेरिति आत्मनेपद विधानात् उपनयीत अत्र कस्मिंश्चित् स्मृतिवाक्ये एवं वर्तते, पिता आचार्य समीपं माणवकं नयते। तेन ये अत्र नियः सम्मानन संजनाचार्य आचार्यकरण ज्ञानभूति विगणन अव्ययेषु नियः इति आचार्यकरण विशिष्टे धात्वर्थे नयतेः आत्मनेपद विधानात् तस्य आचार्यक हेतुत्वं साक्षात् उपनयनस्य न संभवति। उपनीयतु यः शिष्यं वेदमध्यापयेद् द्विजः सकल्पं सरहस्यं च तमाचार्यं प्रचक्षते। यः द्विजः आचार्यम् उपनीय, अत्र उपनयनस्य केवलं पितुः आचार्य समीपे नयनम् इति एव उपनयनम् इति पक्षः अत्र व्याव्रियते। उपनीयतु यः शिष्यम् उपनीय अर्थात संस्कारादिभिः सकल्पं सरहस्यं च तमाचार्यं प्रचक्षते इति तस्योपनयनपूर्वक फलकत्वस्मरणात् उपनयनपूर्वकं माणवकम् उपनीय तमध्यापयित इत्येव अस्य फलं। किन्तु अध्यापन द्वारेण इति अनया प्रणालिकया, अनया रीत्या, अनया पद्धत्या तस्य अध्यापनांगत्वं प्रत्याय्यत इति उपपादनीयम्। तस्य किन्तु अध्यापन अत्र किन्तु ये अत्र मन्ये पूर्वपक्षः अत्र आगतः निर्वर्तनद्वारेण अनया प्रणालिका तस्य अध्यापनांगत्वं प्रत्याय्यत, उपनयनस्य अध्यापनांगत्वं प्रत्याय्यत इति उत्पादनीयम्। एवं अत्र बहु वर्तते, तत्र शाखाभेदेन देशाचारः कुलाचारः, तत्र यतो हि आचार्यस्य एव श्रौते स्मार्तेषु कर्मस्वधिकारः भवति, माणवकानां न भवति। केषाञ्चित् मते तु माणवकानां सन्ध्यावन्दने अधिकारः नास्ति, उपकुर्वाणानां माणवकानां सन्ध्यावन्दनादौ अपि अधिकारः नास्ति। यतो हि आचार्यः स्वतः उपनीतः, अधीतवेदः, समावर्तितः, प्रतिपन्नगारः स्तः, अभिसम्पद्यमानः, श्रौते ब्राह्मणानां स्मार्ते कर्मणि अध्ययने अध्यापने च अधिक्रियते। एवमेव उपनयनस्य एव आपाततः परम्परया अध्यापनेऽपि किं भवति,
अध्यापनाङ्गत्वम् अपि भवति उपनयनस्य। एवं द्वारविचारे तस्य ध्यानाङ्गत्वम् एव सिद्ध्यति। कथम्? उपनयनस्य निर्वर्तकत्वम् अपि न साक्षात्, किन्तु उपनयनेन विना नोपनेयस्य आचार्य समीप प्राप्तिः। उपनेय आचार्यस्य समीप प्राप्ति उपनयने न भवति। उपनयनस्य यस्य नैरुक्तिको अर्थः नीय प्रापणार्थक धातोः तत् आचार्य समीपे प्राप्तिं विना न भवति। तां विना उपसदनं विना अध्ययनं न भवति। अध्ययनं विना अध्यापनं न भवति। तदपि परंपरया उपपादनीयम्। तो अस्य वैकल्पिकेन यत् पुरा निराकृतम्, इदानीम् उच्यते यत् उपनयनस्यापि परंपरया सम्पाद्यते। कदाचित् एवम् अपि भवति, ये केन छिद्रेण अस्य शूद्राध्ययनम् इति नाम भवति। उपनयन गुरुकुलवासादि नियमोपेतः सन्ध्यावन्दनादिकं विना एव यैः वेदाध्ययनं कृतम्। भवतां ध्वनिः न आयाति पंडितजी। एवं ईदृशस्य उपरि मम ध्वनिः तत्र श्रूयते न वा? मम हाँ, इदानीं श्रूयते। रुद्राध्ययनेन अविधिपूर्वकम् उपनीतेन अपि अध्यापयितुं शक्यते। तो तन्निराकरणाय अत्र उच्यते श्रीकण्ठाचार्येण नै अस्य अप्पय्यदीक्षितेन उपनयनस्य अध्यापन निवर्तकत्वं साक्षात् तु नास्ति, किन्तु परंपरया सिद्ध्यति। तां विना अध्यापनं नहीं, अध्यापनं विना अध्यापनं विना अध्ययनं विना अध्यापनं न भवति। तो एवं परंपरया उपपादनीयम्। एवं च अस्यां परंपरायाम् अध्ययनस्य प्रथमनिविष्टत्वात् उपनेयगतत्वेन अंतरंगत्वात् उपनेय संस्कारत्व प्रतिपादक द्वितीया श्रुति अनुग्रहात्। प्रथमा श्रुतिः अष्टवर्षं ब्राह्मणम् उपनयीत। द्वितीया श्रुतिः तमध्यापयीत। तो कृष्णं वेदम् अध्यापयीत, साङ्गवेदम् अध्यापयीत। अत्र इहापि विवक्षा वर्तते, एकेनैव गुरुणा षडङ्गवेदः अध्यापनीयः। तां विना अध्यक्ष जातम् उपनयनं विद्यार्थस्य श्रुतितः संस्कारः। आपस्सम्बधर्मसूत्रे उपनयनम् एवं परिभाषितम्। विद्यार्थस्य यः विद्याम् अधिजिगमिषति तस्य श्रुतितः अर्थात् स्ववेदशाखानुसारी संस्कारः उपनयनं भवति इति स्मृत्यनुग्रहात् च। आपस्तंभ धर्मसूत्रः धर्मसूत्राणां स्मृत्याम् अन्तर्भावः यद्वा स्वातन्त्र्यं धर्मसूत्राणां केषाञ्चित् धर्मसूत्राणामपि उपनयनं विद्याजातम् अध्ययनाङ्गत्वे तस्य अग्न्यङ्गत्वे अपि आधानस्य कृतफलोपकारकत्ववद् अध्यापनफलोपकारकत्वस्य उपपत्त्या आत्मवेपनश्रुतेः तदवलम्बनत्वोपपत्तेः। किञ्च आत्मनेपदश्रुत्या एव अध्ययनाङ्गत्वम् उपनयनस्य सिद्ध्यति। तत्र एवं विकल्पेषु सत्सु अपि आत्मनेपदश्रुतिः बलवत्तरा भवति। अतएव उपनयनस्य अध्ययनाङ्गत्वम् एव तावत् सिद्ध्यति। और उपनयनस्य अध्यापनाङ्गत्वम् अपि तत्र स्यात्, तो तच्च परंपरया एव भवति। केचित्सु शाखीयेषु वराह पुराणे वराह स्तंभ वराह श्रौतसूत्रे धर्मसूत्रे तत्र प्रतिवेद उपनयनं भवति। आदौ ऋग्वेदे उपनीयते, ऋग्वेदम् अधीत्य यजुर्वेदे उपनीयते, यजुर्वेदम् अधीत्य सामवेदे उपनीयते। तो एतेषां मते
कृष्णवेदं यस्मिन् वेदे उपनीताः तं वेदम् अधीत्य तस्य अध्यापने अधिकारः भविष्यति। अतएव उपनीतस्य ये अध्यापने अधिकारः तस्मिन् यस्मिन् वेदे उपनीतः तस्य तस्मिन्नेव वेदे उपनीय अध्यापने अधिकारः भवति इति योपरि यदुक्तं परम्परया उपपादनीयम् इत्यस्य एवमपि अर्थः सम्यक् लगति। क्रियाफलस्य कर्तृगामितायां नयतेरात्मनेपदस्य स्वरतञ्जत इति सूत्रेण एव सिद्धत्वात्। इदानीं शङ्का भवति उपनयनं प्रति अङ्गित्वेन उद्देश्यस्य अध्यापनस्य तत्फलस्य आचार्यकस्य च कर्तृगतत्वेपि तस्याध्यापनाङ्गतायां द्वारभूत उपनयनजन्यसंस्कारस्य अकर्तृगतत्वात् आत्मनेपदम् उपपद्यत इति चेत् न। तो अत्र सूत्रे आत्मनेपद विधानस्य अकर्तृ अभिप्रायार्थत्वात् आत्मनेपद श्रुत्या एव अध्ययनाङ्गत्वम् उपनयनस्य सिद्ध्यति। तो अत्र अस्य शङ्का भवति ननु उपनयनं प्रति अङ्गित्वेन उद्देश्यस्य अध्यापनस्य फलस्य आचार्यकस्य च कर्तृगतत्वेपि तस्य अध्यापनाङ्गतायाम् उपनयनस्य केवलम् अध्ययनाङ्गतायाम् इति कैश्चित् न स्वीक्रियते। अध्यापनाङ्गत्वम् अपि कैश्चित् स्वीक्रियते। तो अध्यापनाङ्गतायां द्वारभूत उपनयनजन्यसंस्कारस्य कर्तृगतत्वात् आत्मनेपदम् उपपद्यत इति चेत् न तत्र आत्मनेपदत्वम् अस्य उपनयनजन्यसंस्कारस्य कर्तृगतत्वात् आत्मनेपदम् उपपद्यत इति अपरया युक्त्यापि आत्मनेपदम् इति सिद्ध्यति, किन्तु तत् अत्र निराक्रियते। कथम् इति चेत् न यत् प्रधानं फलमुद्दिश्य क्रियारम्भः तस्य अकर्तृगतत्वयोः एव पदव्यवस्था प्रकरणविषयत्वात्। प्रधानं फलम् उद्दिश्य यस्य क्रियायाः आरम्भः भवति तत् कर्तृगतत्वयोरेव पदव्यवस्था प्रकरणविषयत्वात्। शोभनम् जी। अतएव वृत्तिकारेण स्वरितञ्जत इत्यादि सूत्रे यस्य कस्यचित् फलस्य कर्तृगामित्वमात्रेण आत्मनेपद विधाने यजन्ति पादयाचका पचन्ति पाचका इत्यात्मनेपदं स्यात् तत्रापि दक्षिणादेः कर्तृगामित्वादि इत्याशंका निराकरणाय उक्तं क्रियायाः फलं प्रधानभूतं यदर्थमसौ क्रिया आरभ्यत। क्रियायाः फलं प्रधानभूतं क्रियाया फलं प्रधानभूतम् अच्छा यदर्थं क्रिया आरभ्यते कर्तुरीप्सित तमं कर्म ये क्रियात्र भिन्नं वर्तते। हरिणा चोक्तं यस्यार्थस्य प्रसिद्ध्यर्थम् आरभ्यन्ते पचादयः तत्प्रधानं फलं तेषां न लाभादि प्रयोजनम्। अतएव च भट्टपादैः तथा कामो अर्थसंयोगात् इति तार्तीयादिकरणे यदि कामयेत वर्षुकः पर्जन्यः स्यात् इति नीचैः सदो मिनुयात् इति उपन्यस्तम्। यदि कामयेत नीचैः सदो मिनुयात् इति समानाधिकरण्येन ये डुमीय प्रक्षेपणे अस्माभिः अधीतं 2-3 दिन पूर्वम्। तो इत्यादि उपयुक्त अध्ययनादि उपयुक्त उपनयन संस्कार पूर्वकस्य स्वाध्यायो ध्येतव्य इति स्वविधि प्रयुक्ततया पठ्यताम्। द्वाषष्टितमे पृष्ठे जी। उपनयन संस्कार पूर्वकस्य स्वाध्यायो ध्येतव्य इति स्वविधि प्रयुक्ततया प्राप्तस्य स्वविधि प्रयुक्ततया प्राप्तस्य नियमोपासित आचार्य मुखलब्धाक्षर ग्रहण रूपस्य अर्थज्ञानफलस्य
अतः ये इत्यपि अस्माभिः पठितं वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं युक्तम्। अत्र पूर्वभावित्वम् आनन्तर्यम् इति वेद स्वाध्यायानन्तर्यं तु सामान्यम् इति लिखितम्। स्वाध्याय अस्मदादीनां शङ्करभाष्येऽपि स्वाध्यायानन्तर्यं तु सामान्यम् इत्येव प्रतिपादितं। किन्तु ब्रह्मविचारात् एवं विधस्य वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं भवति। अध्ययनस्य अर्थज्ञानफलत्वे अक्षरग्रहणस्य अर्थज्ञानफलम् हेत्वन्तरगर्भविशेषणपूर्वकं विशेष्यं निर्दिशति। वेदाध्ययनस्य अयस्मयादीनि छन्दसि अस्मिन् सूत्रे व्याकरणसूत्रगतश्छन्दशब्दः शब्दवद् अत्र वेदशब्दस्य अंगवेदपरः, वेदशब्दः साङ्गवेदपरः, अन्यथा वेदविशेषणवैयर्थ्यात्। स्वाध्यायो ध्येतव्यः इति विधिवत् विधिविषयत्व उक्त्यैव अध्ययनस्य वेदविषयकत्वसिद्धेः सविशेषणनिर्देशस्य च अयम् अभिप्रायः षडङ्गो वेदो ध्येयः। वेदांगानि समस्तानि कृष्णपक्षेषु संपठेत् इत्यादि स्मृतिभिः। वेदांगानि कृष्णपक्षे संपठेत् और सांग वेदाध्ययनम विधीयत इति व्याकरणादि रूप अध्ययन विधि विधान अन्यथा अनुपपत्या वेदाध्ययन से अर्थ ज्ञानम फलम इति सिद्ध्यति। तो अर्थ ज्ञानम वेदाध्ययन से फलम और उपनयनस्य फलम अक्षर ग्रहण प्रत्यक्षर उच्चारण प्रत्युच्चारण रीत्या वेदाध्ययनम अक्षर ग्रहणम फलम उपनयनस्य अध्ययनस्य वा व्याकरणादिरूपंगाध्ययन विधानान्यन्यथानुपपत्या वेदाध्ययनस्य अर्थज्ञानं फलम् इति सिद्ध्यति। अकिंचितकरस्य अंगत्वायोगात् स्वरवर्णादिनिर्णायक शीक्षादिवत् प्रकृतिप्रत्ययविभागादिभिः अर्थावधारणोपायभूतस्य व्याकरणादेः वेदाध्ययनस्वरूप उपकारत्वासंभवेन फलोपकारकत्वस्य वक्तव्यत्वात् अर्थज्ञानादन्यत्र फले तस्य प्रकृतिप्रत्यय विभागादि दृष्टद्वारेण उपकारकत्वासंभवात् दृष्टस्य व्याकरणादि फलस्य द्वारत्व संभवे अदृष्टद्वारकल्पना योगात् च। अदृष्टद्वारकल्पना योगात् च अदृष्टद्वारेण ये एकाः कारिका वर्तते रामसलाई महाभाग योगादृष्टेन स्वाध्याय किं भवति योगः चरण अभ्यासः ये षड्द्वाराः वाचाम् उपलब्धेः षड्द्वाराणि सन्ति, द्वाराः सन्ति। ननु षडङ्गो वेदो अध्येय इत्यादिषु स्मृतिषु व्याकरणादेः अध्ययनमात्रं विधीयते न तु तदर्थावगम पर्यन्तम् अध्ययनम्। षडङ्गो वेदो ध्येय व्याकरणादेः अध्ययनमात्रं विधीयते तदर्थावगम पर्यन्तम् अध्ययनम् नास्ति कि व्याकरणेऽपि तो अर्थावगमः विना तु व्याकरणं किमपि न भवति। तो यत्र व्याकरणम् इत्यनेन यथा माणविकेभ्यः अष्टाध्यायी इत्यादीनाम् अभ्यासः क्रियते, अष्टाध्यायी कंठस्थं कृत्वा और तस्य पारायणं क्रियते किन्तु अर्थावगतिर्न भवति। भवतां ध्वनिः सम्यक् न श्रूयते। अत्रैव अस्मि स्वान्ते। अच्छा षडङ्गो वेदोऽध्याय तत्र व्याकरण अध्ययन
व्याकरणाध्ययनस्य वेदाध्ययने वेदाध्ययनवत् व्याकरणाध्ययनम् अपि अर्थावगतिं विना एव भवति वा? शान्ते यथा वेदे वेदे नियमः तथा तत्रापि नियमः स्वामिपद ननक्तं न भुक्त्वा प्रब्रूयात् ब्रह्मराशिः इति स्वामिपद इति उक्तमस्ति। प्रब्रूयात् ब्रह्मराशिः। हाँ ननक्तं न भुक्त्वा हम्म। न ननक्तं न भुक्त्वा प्रब्रूयात् ब्रह्मराशिः इति अनुशासनं तत्र अस्ति। नहीं अत्र अर्थज्ञानपूर्वकम् इति इत्यस्य आग्रहः वर्तते। नहीं तत् अध्ययनं तु शब्दराशि तदधीते तद्वेद तदधीते तद्वेद इति सूत्रम्। तदधीते तद्वेद तत्र अध्ययनमेव शब्दरस्य वयमः अध्ययनम् अर्थावगम एव भवति। नहीं सम्पद अध्ययनं पृथक् अस्ति वेद पृथक् अस्ति। तदधीते तद्वेद अध्ययनक्रिया भिन्ना वेदक्रिया भिन्ना अतः अध्ययनं तु शब्दराशि मात्रग्रहणं सम्पद अध्ययनं शब्दराशि मात्रग्रहणम् अर्थात् गतिं विना भी शब्दराशि ग्रहणम् अध्ययनम्। हाँ जी सर अध्ययनम्। एकवारं पुनः ये उद्घाट्यतां 25 कः पृष्ठः कः वर्तते? पृष्ठः को आसीत् इति क्वचित् अन्यत्र अवगतः। अच्छा तावत् अथ उपनयनाश्रिता ये वयो विशेषलक्षणाः गुणाः तेषाम् उपनेयार्थत्वात् आश्रयप्रधानभूत उपनयनफलस्यापि फलत्वेन तादार्थं वक्तव्यम् इति उपनेयस्य अध्ययनं पठ्यतां मणिजी। भवतां ध्वनिः न आयाति। इदानीम् आयाति सम्पद सम्यक् जी जी सम्पद क्षम्यतां अहं म्यूट् आतम्। अयस्मयादीनि छन्दसि इति व्याकरणसूत्रगत छन्दश्शब्दवत् अत्र इति अत्रत्य वेदशब्दसाङ्गेव साङ्गवेदपरः अन्यथा वेद विशेषण वैयर्थ्यात् स्वाध्यायो धेतव्य इति विधि विषयत्वोक्त्यैव अध्ययनस्य वेद विषयकत्व सिद्धेः सविशेषण निर्देशस्य च अयम् अभिप्रायः षडङ्गो वेदो ध्येयः वेदांगानि समस्तानि कृष्णपक्षेषु सम्पठेत् इत्यादि स्मृतिभिः शाङ्गवेदाध्ययनं विधीयत इति व्याकरणादि रूप अंगाध्ययन विधिना अन्यथा अनुपपत्या वेदाध्ययनस्य अर्थज्ञानं फलमिति सिद्ध्यति। अकिंचित करस्य मम ध्वनि आयाति सञ्जना? आम् सम्यक्। अकिंचित करस्य अंगत्वयोगात् स्वरवर्णादि निर्णायक शिक्षादिवत् प्रकृति प्रत्यय विभागादिभिः
अर्थावधारणोपायभूतस्य व्याकरणादेः वेदाध्ययनस्वरूपोपकारकत्वासम्भवेन फलोपकारकत्वस्य वक्तव्यत्वाद् अर्थज्ञानात् अन्यत्र फले तस्य प्रकृतिप्रत्ययविभागादिदृष्टद्वारेणोपकारकत्वसम्भवात् दृष्टस्य व्याकरणादिफलस्य द्वारत्वसम्भवे अदृष्टद्वारकल्पना योगाच्च। ननु षडङ्गो वेदोध्येयः इत्यादि स्मृतिषु अदृष्ट द्वार कल्पना अयोगाच्च अत्र विच्छेदः वर्तते यद्वा कल्पना योगाच्च कल्पना योगाच्च दीर्घः कल्पना योगाच्च कल्पनाया योगः कल्पना योगाच्च ननु षडङ्गो वेदोध्येयः इत्यादि स्मृतिषु व्याकरणादेः अध्ययनमात्रं विधीयते न तु तदर्थावगमपर्यन्तम् अध्ययनम्। अतः न दृष्टद्वारलाभ इति चेन्न। प्रकृतिप्रत्ययविभागादि ज्ञानफलकस्य व्याकरणादेः अङ्गत्वान्यथानुपपत्त्यैव तदध्ययनस्य अर्थज्ञानपर्यन्तत्वसिद्धेः। अन्यथा तस्य अदृष्टार्थाङ्गत्वप्रसङ्गात्। एवं च अङ्गाध्ययनस्य अर्थज्ञानपर्यन्तत्वान् न्यायेनापि वेदाध्ययनस्य अर्थज्ञानपर्यन्तत्वसिद्धिरितिः। एवं अर्थज्ञानफलकतया स्वाधिकारेण स्वविधिना एव अध्ययनस्य प्रयुक्तिर्नाध्यापनविधिना इति तस्य पूर्ववृत्तित्वम् उपपद्यत इति आह ब्रह्मविचारात् पूर्वभावित्वं युक्तम् इति। वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं पूर्वभावित्वं जी भाष्ये एवं लिखितं समझ। प्रथमाध्यापन विधि प्रयुक्तत्वे तस्य पूर्ववृत्तत्वानुपपत्ति इति चेत् तदुच्यते अध्यापन विधि प्रयुक्तत्वे अन्यतो लब्धानुष्ठाने तस्मिन् अर्थज्ञानकामोधिकारी न कल्पनीयः। विक्वजिदादिषु अनुष्ठानार्थमेव अधिकारी कल्पनात् विधिनाम् अधिकारी पर्यवसायित्वनियमस्य अप्रामाणिकत्वात्। अन्यथा काम्यविधिना फलपर्यन्तत्व दर्शनमात्रेण निषेधनैमित्तिकविध्योः अपि तत्कल्पना प्रसंगात्। एवं च अध्ययनविधेः अर्थज्ञानपर्यन्तत्वाभावेन विचाराभावे विदुषीभावपर्यन्तस्य अवहननविधेः आवृत्त्यभाव इव अनुपपत्त्यभावाद् विचारोऽपि न विद्याक्षिप्तः स्यात्। ननु अध्ययनविधिना क्षिप्तोऽपि विचारः क्रतुविधिभिः अनुष्ठेयार्थज्ञानम् अपेक्षमाणैः आक्षिप्तः स्यात् इति चेन्मा एवम्। तत्क्रतुविधेयो हि तत्कृत्वानुष्ठानकाले व्रीहि यवपशु तत्क्रतुविधयो हि तत्कृतु अनुष्ठानकाले व्रीहि यवपशु आज्यादिकम् इव अनुष्ठेयार्थज्ञानम् अपि तत्कृतमात्रोपयुक्तम् अपेक्षन्ते न तु स्वाध्यायग्रहणानन्तरम् एव कृष्ण स्वाध्यायार्थ ज्ञानम् अपेक्षन्ते। तत्क्रतु अनुष्ठानकाले तत्तन्मात्रोपयोग्यर्थज्ञानं तु उपदेष्टवचनादिष्टकी संभवति इति न नियमेन विचाराक्षेपः सिद्ध्येत। ननु अध्ययनविधेः अर्थज्ञानपर्यन्तत्वा अंगीकारेऽपि वेदव्याख्यानेन पित्रादिवचनेन वा न्यायविचारं विनापि अस्य वाक्यस्य अयम् अर्थ इति न्यायसिद्धार्थकथनरूपेण स्वाध्यायार्थज्ञानं सिद्ध्यति इति नियमेन विचाराक्षेपो न सिद्ध्यति इति तुल्यम् इति चेन्न। शब्दानाम् अनन्ताद्वया वेदव्याख्यानेन ननु अत्र शंका किं वर्तते अध्ययनविधेः अर्थज्ञानपर्यन्तत्वात् अंगीकारेऽपि अध्ययनविधि अक्षरग्रहणम् और पदार्थग्रहणपर्यन्तम् अंगीकारेऽपि वेदव्याख्यानेन पित्रादिवचनेन वा न्यायविचारं विनापि अस्य वाक्यस्य अयमर्थ इति न्यायसिद्धार्थकथनरूपेण स्वाध्यायार्थज्ञानं सिद्ध्यति इति निगमेन विचाराक्षेपो न सिद्ध्यति तुल्यम् इति चेत् न। वेदव्याख्यानेन
पित्रादिवचनेन वा तत्र न्यायविचारं विना तन्न सिद्ध्यति। प्रयोज्यवृद्धः प्रयोज्यवृद्धः प्रयोजकवृद्धः और तत्र नियोगादिवाक्येभ्यः अनेन किमपि प्रयत्नं सैन्धवं मानय देहि इत्यादि विधौ तत्र वाक्यार्थविचारं मन्तरेण न्यायविचारं विना वाक्यस्य अर्थः न सिद्ध्यति। स्वाध्यायार्थज्ञानं न सिद्ध्यति इति नियमेन विचाराक्षेपो न सिद्ध्यति। तो तत्र उभयत्र विचाराक्षेपः तत्र विचारापेक्षा विचारस्य अनिवार्यत्वम् उभयत्र सामान्यं तुल्यम् इति चेत् न शब्दानाम् आनन्त्यात् व्याकरणं विना सिद्धरूपप्रदर्शनेन सकलसाधुशब्दज्ञानस्य एव वेदवाक्यानाम् आनन्त्येन न्यायविचारं विना प्रतिवाक्यं वाक्यप्रदर्शनेन सकलवेदार्थज्ञानस्य सम्पादयितुम् अशक्यत्वात्। शब्दानाम् आनन्त्यं व्याकरणं विना सिद्धरूपप्रदर्शनेन विना तत्र शब्दानां साधुज्ञानं न स्यात्। वेदवाक्यानाम् आनन्त्येन तद्वत् किं वर्तते आनन्त्यात् व्याकरणं विना यथा सकलसाधुशब्दज्ञानं न भवति एवमेव वेदानामपि आनन्त्यं वेदानामपि आनन्त्येन न्यायविचारं विना प्रतिवाक्यम् अर्थप्रदर्शनेन सकलवेदार्थज्ञानस्य सम्पादयितुम् अशक्यत्वात्। अशक्यम्। जी। तुल्यरूपेषु हि वाक्येषु न्यायसिद्धा परस्पर भिन्नार्थव्यवस्था तुल्यरूपेषु शब्देषु षत्वणत्व तदभावादिव्यवस्था षत्वणत्वादिसंज्ञा अणत्वादि ज्ञापकं विना एव न्यायविचारं विना श्रमणः प्रत्ययं गृहीतुम् अशङ्करेण धारयितुं च अशक्या। तथा हि कथम् उद्भिदादि शब्दवैलक्षण्येन अर्थान्तरगूढत्वा विशेषेऽपि शेनेन विचरन् यजेत पञ्चादशानि इत्यादिषु शेनयाजादि शब्दानां कर्मनामत्वं दध्ना जुहोति पयसा जुहोति इत्यादिषु दध्यादि शब्दानां न कर्मनामत्वं। कथं च कर्मनामत्वेऽपि राजसूयेन स्वराज्यकामो यजेत अग्निहोत्रं जुहुयात् स्वर्गकाम इत्यादिषु राजसूयाग्निहोत्रादि शब्दानां सन्निहित याग होम नामत्वं ज्योतिष्टोमेन सर्वकामो यजेत दर्शपूर्णमासाभ्यां सर्वकामो यजेत इत्यादि श्रुतिषु ज्योतिष्टोम दर्शपूर्णमासादि शब्दानां सन्निहित यागेषु कतिपय यागनामत्वं। कथंच माशम् अग्निहोत्रं जुहोति वारुण्यानिष्काशेन तुश्चैवाभृतं यान्ति इत्यादिषु अग्निहोत्र अवभृत आदि शब्दानाम् अन्यत्र किंचित कर्मनामत्वेन सिद्धानां कुंड प्रकाशादि प्रकरणान्तर्गतानां कर्मान्तरनामत्वम्। आज्यभागो यजति यज्ञाय एव स्रुवेण आधारयति इत्यादिषु आधार आज्यभाग आधार आज्य ये आधार होते आधार आज्यभागादि शब्दानाम् अन्यत्र किंचित कर्मनामत्वेन सिद्धानां गृहमेधीयोपसदादि प्रकरणान्तर्गतत्वेपि प्रसिद्धकर्म परामर्शित्वात्। कथं च कर्म कर्तृबहुत्वश्रवणविशेषेऽपि द्वादशाहं ऋद्धिकामा उपेयो सत्रमासीरन् इत्यादिषु विहितानां सत्राणाम् अनेककर्तृकत्वं सत्राद् उदवशाय पृष्ठशमनीयेन सहस्रदक्षिणेन यजेरन् इति विहितस्य पृष्ठशमनीयस्य ऐककर्तृकत्वम्। कथञ्च मन्त्रार्थवादयोः पारार्थ्यविशेषेऽपि मन्त्रोक्तं फलम् अंगेषु अन्वेति न अर्थवादोक्तम्। कथञ्च मन्त्रोक्त अविशेषेऽपि सूक्तवाकादिमन्त्रोक्तम् आयुरादिफलं विवक्षितं न तु इडोपाह्वानादिमन्त्रोक्तं यज्ञपति
वृद्ध्यादिकम् कथञ्च व्रीहिं प्रोक्ष्यति व्रीहि न भवन्ति इत्यादिषु विहितानां व्रीहिधर्माणां पुरोडास साधनत्वविशेषाद्यव विशेषाद्यवसाधारण्यं रथन्तरे प्रस्तूयमाने सस्मीलये इत्यादिषु विहितानां रथन्तरधर्माणां पृष्ठस्तोत्र स्तोत्रसाधनत्वविशेषेऽपि न बृहत्साधारण्यम् कथञ्च तान् पर्यग्नीकृतान् सृजति ब्रह्म साज्ञालभत इत्यत्र वाजपेयगत प्राजापत्यपशूनाम् ईशानाय परश्वत आलभते तान् पर्यग्नीकृतान् सृजति इत्यत्रैव तदन्ताङ्गरीति विधानं न भवति किन्तु आलम्भोत्कर्ष विधानार्थ प्राप्त तात्कालिक पाशुक व्यापारो परम अनुवादम अत्र उत्सृजति पंचशारदीये तु चतुर्षु संवत्सरेषु सप्तदशानाम् उक्षणाम् उत्सृजति तदन्ताङ्गरीति विधानम् एव न तु पंचम संवत्सर तदंतांगी तदंकांति रीति विधानमेव तदंतांगी जी जी तदंतांगी रीति विधानमेव न तो पंचम संवत्सर कर्तव्यालंभ उत्कर्षार्थ प्राप्त तात्कालिक तद व्यापारो परमाहु जी। कथम च विज्ञानमानंदम ब्रह्म इत्यादि श्रुतियुक्ता भेदः तात्विक स्वरूपा भेदः न तु सर्वं खल्विदं ब्रह्म इत्यादि श्रुतियुक्त इत्यादि संदेह परंपराम उत्तीर्य उपदेश मात्र लब्धम एतादृशम अर्थम कह श्रद्धधीत जी कथंचित् विज्ञानमानंदम ब्रह्म तात्विक स्वरूपा भेदः न तु सर्वं खल्विदं ब्रह्म इत्यादि श्रुति संदेह परंपराम उत्तीर्य संदेह परंपराम उत्तीर्य आग्रे पठ्यताम् उपदेश तादृशम् अर्थः कः सन्दधीत श्रद्धधीत श्रद्धदानो वा हृदय शंकरेण को धारयेत् यदि तत्र केवलं श्रद्धा मात्रे कः श्रद्धधीत यदि केवलम् एषु श्रद्धा अपि स्यात् चेत् तत्र अस्य एनं हृदये कः धारयेत् तत्र श्रद्धास्पदेषु नानासु विषयेषु येषु अपि सर्वं खल्विदं ब्रह्म और सत्यं ज्ञानमनन्तं ब्रह्म प्रभृति वाक्येषु अपि श्रद्धा एव तावत् स्यात् सत्यं संशय दीर्घं यावत् अद्य एतावता विरमिष्यामः अत्र चिह्नं देयं कियत्पर्यन्तम् अधीतम् अस्माभिः जी हैलैट् शक्यते भवतां सिस्टम् इत्यस्मिन् जी करिष्यामि संशय ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय गुरवे बुद्धिसाक्षिणे ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मो परमार्थावभासि नारायण आचार्य च पंत स्वामी चरण नारायण नमो नारायण।